अथ 52 सर्गः। प्रभातायाम् तु शर्वर्याम् पृथुवक्षा महायशाः उवाच रामः सौमित्रिम् लक्ष्मणम् शुभलक्षणम्। भास्करोदयकालोऽसौ गता भगवती निशा। असौ सुकृष्णो विहगः कोकिलस्तात कूजति। बर्हिणानाम् च निर्घोषः श्रूयते नदताम् वने। तरामजाह्नवीम् सौम्य शीघ्रगाम् सागरङ्गमा। विज्ञाय रामस्य वचः सौमित्रिर्मित्रनन्दनः। गुहमामन्त्र्य सूतम् च सोऽतिष्ठद्भ्रातुरग्रतः। स तु रामस्य वचनम् निशम्य प्रतिगृह्य च स्थपतिस्तूर्णमाहूय सचिवानिदमब्रवीत्। तस्य वाहनसंयुक्ताम् कर्णग्राहवतीम् शुभाम् सुप्रताराम् दृढाम् तीर्थे शीघ्रम् नावमुपाहर। तन्निशम्य गुहादेशम् गुहामात्यो गतो महान्। उपोह्य रुचिराम् नावम् गुहाय प्रत्यवेदयत्। ततः स प्राञ्जलिर्भूत्वा गुहो राघवमब्रवीत्। उपस्थितेयम् नौर्देव भूयः किङ्करवाणि ते। तवामरसुतप्रख्यतर्तुम् सागरगामिनी। नौरियम् पुरुषव्याघ्र शीघ्रमारोह सुव्रता। अथोवाच महातेजा रामो गुहमिदम् वचः। कृतकामोऽस्मि भवता शीघ्रमारोप्यतामिति। ततः कलापान् सन्नह्य खड्गौ बद्ध्वा च धन्विनौ। जग्मतुर्येण ताम् गङ्गाम् सीतया सह राघवौ। राममेवम् तु धर्मज्ञमुपागत्य विनीतवत्। किमहम् करवाणीति सूतः प्राञ्जलिरब्रवीत्। ततोऽब्रवीद्दाशरथिः सुमन्त्रम् स्पृशन् करेणोत्तमदक्षिणेन। सुमन्त्र शीघ्रम् पुनरेव याहि राज्ञः सकाशे भव चाप्रमत्तः। निवर्तस्वेत्युवाचैनमेतावद्धि कृतम् मम। रथम् विहाय पद्भ्याम् तु गमिष्यामो महावनम्। आत्मानम् त्वभ्यनुज्ञातमवेक्ष्यार्तः स सारथिः। सुमन्त्रः पुरुषव्याघ्रमैक्ष्वाकमिदमब्रवीत्। नातिक्रान्तमिदम् लोके पुरुषेणेह केनचित्। तव सभ्रातृभार्यस्य वासः प्राकृतवद्वने। न मन्ये ब्रह्मचर्ये वा स्वधीते वा फलोदयः। मार्दवार्जवयोर्वापि त्वाम् चेद्यसनमागतम्। सह राघव वैदेह्या भ्रात्रा चैव वने वसन्। त्वम् गतिम् प्राप्स्यसे वीरत्रीन् लोकांस्तु जयन्निव। वयम् खलु हता राम ये त्वया ह्युपवञ्चिताः। कैकेय्यावशमेष्यामः पापाया दुःखभागिनः। इति ब्रुवन्नात्मसमम् सुमन्त्रः सारथिस्तदा। दृष्ट्वा दूरगतम् रामम् दुःखार्तो रुदते चिरम्। ततस्तु विगते बाष्पे सूतम् स्पृष्ट्वोदकम् शुचिम्। रामस्तु मधुरम् वाक्यम् पुनः पुनरुवाच तम्। इक्ष्वाकूणाम् त्वया तुल्यम् सुहृदम् नोपलक्षये। यथा दशरथो राजा माम् न शोचेत्तथा कुरु। शोकोपहत चेताश्च वृद्धश्च जगतीपतिः। कामभारावसन्नश्च तस्मादेतद्ब्रवीमि ते। यद्यथा ज्ञापयेत् किञ्चित् समहात्मा महीपतिः। कैकेय्याः प्रियकामार्थम् कार्यम् तदविकाङ्क्षया। एतदर्थम् हि राज्यानि प्रशासति नराधिपाः। यदेषाम् सर्वकृत्येषु मनो न प्रतिहन्यते। यद्यथा स महाराजो नालीकमधिगच्छति। न च ताम् यतिशोकेन सुमन्त्र कुरु तत्तथा। अदृष्टदुःखम् राजानम् वृद्धमार्यम् जितेन्द्रियम्। ब्रूयास्त्वमभिवाद्यैव मम हेतोरिदम् वचः। न चाहमनुशोचामि लक्ष्मणो न च शोचति। अयोध्यायाश्च्युताश्चेति वने वत्स्यामहेति वा। 14 वर्षेषु निवृत्तेषु पुनः पुनः। लक्ष्मणम् माम् च सीताम् च द्रक्ष्यसे शीघ्रमागतान्। एवमुक्त्वा तु राजानम् मातरम् च सुमन्त्र मे। अन्याश्च देवीः सहिताः कैकेयीम् च पुनः पुनः। आरोग्यम् ब्रूहि कौसल्यावथ पादाभिवन्दनम्। सीताया ममाचार्यस्य वचनाल्लक्ष्मणस्य च। ब्रूयाश्चापि महाराजम् भरतम् क्षिप्रमानय। आगतश्चापि भरतस्थाप्यो नृपमते पदे। भरतम् च परिष्वज्य यौवराज्येऽभिषिच्य च। अस्मत्सन्तापजम् दुःखम् न त्वामभिभविष्यति। भरतश्चापि वक्तव्यो यथा राजनिवर्तसे तथा मातृषु वर्तेथाः सर्वास्वेवा विशेषतः। यथा च तव कैकेयी सुमित्रा च विशेषतः तथैव देवी कौसल्या मम माता विशेषतः। तातस्य प्रियकामेन यौवराज्यमवेक्षत। लोकयोरुभयोः शक्यम् नित्यदा सुखमेधितुम्। निवर्त्यमानो रामेण सुमन्त्रः प्रतिबोधितः। तत्सर्वम् वचनम् श्रुत्वा स्नेहात् काकुत्स्थमब्रवीत्। यदहम् नोपचारेण ब्रूयाम् स्नेहादविक्लवम्। भक्तिमानिति तत्तावद्वाक्यम् त्वम् क्षन्तुमर्हसि। कथम् हि त्वद्विहीनोऽहम् प्रतियास्यामि ताम् पुरीम्। तव तात वियोगेन पुत्रशोकातुरामिव। स राममपि तावन्मे रथम् दृष्ट्वा तदा जनः। विना रामम् रथम् दृष्ट्वा विदीर्येतापि सा पुरी। दैन्यम् हि नगरी गच्छेद्दृष्ट्वा शून्यमिमम् रथम्। सूतावशेषम् स्वम् सैन्यम् हतवीरमिवाहवे। दूरेऽपि निवसन्तम् त्वाम् मानसेनाग्रतस्थितम्। चिन्तयन्तोऽद्य नूनम् त्वाम् निराहाराः कृताः प्रजाः। दृष्टम् तद्वै त्वया राम यादृशम् त्वत्प्रवासने। प्रजानाम् सङ्कुलम् वृत्तम् त्वच्छोकक्लान्तचेतसाम्। आर्तनादो हि यः पौरैरुन्मुक्तस्त्वत्प्रवासने। सरथम् माम् निशाम्यैव कुर्युः शतगुणम् ततः। अहम् किम् चापि वक्ष्यामि देवीम् तव सुतो मया। नीतोऽसौ मातुलकुलम् सन्तापम् मा कृथा इति। असत्यमपि नैवाहम् ब्रूयाम् वचनमीदृशम्। कथमप्रियमेवाहम् ब्रूयाम् सत्यमिदम् वचः। मम तावन्नियोगस्थास्त्वद्बन्धुजनवाहिनः। कथम् रथम् त्वया हीनम् प्रवाह्यन्ति हयोत्तमाः। तन्न शक्ष्याम्यहम् गन्तुमयोध्याम् त्वदृते नघा। वनवासानुयानाय मामनुज्ञातुमर्हसि। यदि मे याचमानस्य त्यागमेव करिष्यसि। सरथोऽग्निम् प्रवेक्ष्यामि त्यक्तमात्र इह त्वया। भविष्यन्ति वने यानि तवो विघ्नकराणि ते। रथेन प्रतिबाधिष्ये तानि सर्वाणि राघव। त्वत्कृतेन मया प्राप्तम् रथचर्या कृतम् सुखम्। आशंसे त्वत्कृतेनाहम् वनवासकृतम् सुखम्। प्रसीदेच्छामि ते रण्ये भवितुम् प्रत्यनन्तरः। प्रीत्याभिहितमिच्छामि भव मे प्रत्यनन्तरः। इमेऽपि च हया वीर यदि ते वनवासिनः। परिचर्यान् करिष्यन्ति प्राप्स्यन्ति परमाम् गतिम्। तव शुश्रूषणम् मूर्ध्ना करिष्यामि वने वसन्। अयोध्याम् देवलोकम् वा सर्वथा प्रजहाम्यहम्। न हि शक्या प्रवेष्टुम् सा मयायोध्या त्वया विना। राजधानी महेन्द्रस्य यथा दुष्कृतकर्मणा। वनवासे क्षयम् प्राप्ते ममैष हि मनोरथः। यदनेन रथेनैव त्वाम् वहेयम् पुरीम् पुनः। 14 हि वर्षाणि सहितस्य त्वया वने। क्षणभूतानि यास्यन्ति शतसङ्ख्यानि चान्यथा। भृत्यवत्सल तिष्ठन्तम् भर्तृपुत्रगते पथि। भक्तम् भृत्यम् स्थितम् स्थित्या न मा त्वम् हातुमर्हसि। एवम् बहुविधम् दीनम् याचमानम् पुनः पुनः। रामो भृत्यानुकम्पीतु सुमन्त्रमिदमब्रवीत्। जानामि परमाम् भक्तिमहन्ते भर्तृवत्सला। शृणु चापि यदर्थम् त्वाम् प्रेषयामि पुरीमितः। नगरीम् त्वाम् गतम् दृष्ट्वा जननी मे यवीयसी। कैकेयी प्रत्ययम् गच्छेदिति रामो वनम् गतः। विपरीते तुष्टिहीना वनवासम् गते मयि। राजानम् नातिशङ्केत मिथ्यावादीति धार्मिकम्। एष मे प्रथमः कल्पो यदम्बा मे यवीयसी। भरतारक्षितम् स्फीतम् पुत्रराज्यमवाप्स्यते। मम प्रियार्थम् राज्ञश्च सुमन्त्रत्वम् पुरीम् व्रज। सन्दिष्टश्चापि यानर्थांस्तांस्तान् ब्रूयास्तथा नथा। इत्युक्त्वा वचनम् सूतम् सान्त्वयित्वा पुनः पुनः। गुहम् वचनमक्लीबो रामो हेतुमदब्रवीत्। नेदानीम् गुहयोग्योऽयम् वासो मे सजने वने। अवश्यमाश्रमे वासः कर्तव्यस्तद्गतो विधिः। सोऽहम् गृहीत्वा नियमम् तपस्विजनभूषणम्। हितकामः पितुर्भूयः सीताया लक्ष्मणस्य च। जटाः कृत्वा गमिष्यामि न्यग्रोधक्षीरमानय। तत्क्षीरम् राजपुत्राय गुहः क्षिप्रमुपाहरत्। लक्ष्मणस्यात्मनश्चैव रामस्तेनाकरोज्जटाः। दीर्घबाहुर्नरव्याघ्रो जटिलत्वमधारयत्। तौ तदाचीरसम्पन्नौ जटामण्डलधारिणौ। अशोभेतामृषिसमौ भ्रातरौ रामलक्ष्मणौ। ततो वैखानसम्मार्गमास्थितः सह लक्ष्मणः। व्रतमादिष्टवान् रामः सहायम् गुहमब्रवीत्। अप्रमत्तो बले कोशे दुर्गे जनपदे तथा। भवेथा गुहराज्यम् हि दुरारक्षतमम् मतम्। ततस्तम् समनुज्ञाप्य गुहमिक्ष्वाकुनन्दनः। जगामतूर्णमव्यग्रः सभार्यः सह लक्ष्मणः। स तु दृष्ट्वा नदीतीरे नावमिक्ष्वाकुनन्दनः। तितीर्षुः शीघ्रगाम् गङ्गामिदम् वचनमब्रवीत्। आरोहत्वम् नरव्याघ्रस्थितान्नावमिमाम् शनैः। सीताम् चारोपयान् वक्षम् परिगृह्य मनस्विनीम्। सभ्रातुः शासनम् श्रुत्वा सर्वमप्रतिकूलयन्। आरोप्य मैथिलीम् पूर्वमारुरोहात्मवांस्ततः। अथारुरोह तेजस्वी स्वयम् लक्ष्मणपूर्वजः। ततो निषादाधिपतिर्गुहो ज्ञातीन चोदयत्। राघवोऽपि महातेजा नावमारुह्यताम् ततः। ब्रह्मवत्क्षत्रवच्चैव जजापहितमात्मनः। आचम्य च यथाशास्त्रम् नदीम् ताम् सह सीतया। प्रणमत्प्रीतिसन्तुष्टो लक्ष्मणश्च महारथः। अनुज्ञाय सुमन्त्रम् च सबलम् चैव तम् गुहम्। आस्थाय नावम् रामस्तु चोदयामास नाविकान्। ततस्तैश्चालिता नौका कर्णधारसमाहिता। शुभस्फ्यवेगाभिहता शीघ्रम् सलिलमत्यगात्। मध्यम् तु समनुप्राप्य भागीरथ्यास्त्वनिन्दिता। वैदेही प्राञ्जलिर्भूत्वा तान्नदीमिदमब्रवीत्। पुत्रो दशरथस्यायम् महाराजस्य धीमतः। निदेशम् पालयत्वेनम् गङ्गे त्वदभिरक्षितः। 14 हि वर्षाणि समग्राण्युष्य कानने। भ्रात्रा सह मया चैव पुनः प्रत्यागमिष्यति। ततस्त्वाम् देवि सुभगे क्षेमेण पुनरागता। यक्ष्ये प्रमुदिता गङ्गे सर्वकामसमृद्धिनी। त्वम् हि त्रिपथगे देवि ब्रह्मलोकम् समक्षसे। भार्या चोदधिराजस्य लोकेऽस्मिन् सम्प्रदृश्यसे। सा त्वाम् देवि नमस्यामि प्रशंसामि च शोभने। प्राप्तराज्येन रव्याघ्रे शिवेन पुनरागते। गवाम् 100,000 च वस्त्राण्यन्नम् च पेशलम्। ब्राह्मणेभ्यः प्रदास्यामि तव प्रियचिकीर्षया। सुराघटसहस्रेण मांसभूतौदनेन च। यक्ष्ये त्वाम् प्रीयताम् देवि पुरीम् पुनरुपागता। यानि त्वत्तीरवासीनि दैवतानि च सन्ति हि। तानि सर्वाणि यक्ष्यामि तीर्थान्यायतनानि च। पुनरेव महाबाहुर्मया भ्रात्रा च सङ्गतः। अयोध्याम् वनवासात्त्वप्रविशत्वनघो नघे। तथा सम्भाषमाणा सा सीता गङ्गामनिन्दिता। दक्षिणादक्षिणम् तीरम् क्षिप्रमेवाभ्युपागमत्। तीरम् तु समनुप्राप्य नावम् हित्वा नरर्षभः। प्रातिष्ठत सह भ्रात्रा वैदेह्या च परम् तपः। अथाब्रवीन्महाबाहुः सुमित्रानन्दवर्धनम्। भव संरक्षणार्थाय सजने विजनेऽपि वा। अवश्यम् रक्षणम् कार्यम् मद्विधैर्विजने वने। अग्रतो गच्छ सौमित्रे सीता त्वामनुगच्छतु। पृष्ठतोऽनुगमिष्यामि सीताम् त्वाम् चानुपालयन्। अन्योन्यस्य हि नो रक्षा कर्तव्या पुरुषर्षभा। न हि तावदतिक्रान्ता सुकरा काचन क्रिया। अद्य दुःखम् तु वैदेही वनवासस्य वेत्स्यति। प्रणष्टजनसम्बाधम् क्षेत्रारामविवर्जितम्। विषमम् च प्रपातम् च वनमद्य प्रवेक्ष्यति। श्रुत्वा रामस्य वचनम् प्रतस्थे लक्ष्मणोऽग्रतः। अनन्तरम् च सीताया राघवो रघुनन्दनः। गतम् तु गङ्गा परपारमाशु रामम् सुमन्त्रः सततम् निरीक्ष्य। अध्वप्रकर्षाद्विनिवृत्तदृष्टिर्मुमोच बाष्पम् व्यथितस्तपस्वी। स लोकपालप्रतिमप्रभावस्तीर्त्वा महात्मा वरदो महानदीम्। ततः समृद्धान् शुभसस्य मालिनः क्रमेण वत्सान्मुदितानुपागमत्। तौ तत्र हत्वा चतुरो महामृगान् वराहमृष्यम् पृषतम् महारुरुम्। आदाय मेध्यम् त्वरितम् बुभुक्षितौ वासाय काले ययतुर्वनस्पतिम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 52 सर्गः।